कर्म करिष्ये ओम जातवेदसे गुणवाम सोममराते यतो निदहति वेदः सनपरिषति दुर्गान् विश्वानामेव संगन्धरितान्यग्निः सामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मबलेषु तिष्ठाः दुर्गां देवीं शरणमहं प्रपद्ये सुतरसतरसे नमः अन्ये त्वं वारयानव्योऽस्वां दुष्टभरिते दुर्गान् विश्वाः ऊर्जवृत्तेव हुताङ्गब्रुवी भवतोकाय तनयाय संयोः विश्वानिनो दुर्गः जातवे दस्यन्तुन्दुनावाचरितारिवर्षे अग्ने त्रिवन्मनसा गृणानो अस्माकं वाध्यविता तनूनाः कृतनागितगुं सहमानपद्यमग्निनमोहयेम परमा ततस्तादुषनं परिषदि दुर्गाविश्वाक्षामद्देवोचरिता यज्ञः क्रोशगमेभ्योद्धरेषु सनाश्च होतानव्यसदस्ते स्वाञ्चाग्ने धर्मं विप्रयस्व शुभ्यं च शोभगमादयस्व गोविन्दश्चमयि ज्योतिषक्तं तमेन्द्रविष्णुरुणसञ्चरेम आगस्य वृक्षमपि संवसानो वैष्णवीं कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे नागरूपे च विद्महे जरत्कारुपत्नी च धीमहि तन्नो मानसा प्रचोदयात् श्रीमानसा देव्यै नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि नवरत्नखचित हेमसिंहासनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि उपचारिकस्नानं समर्पयामि क्षीरस्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि वस्त्रार्थं नूतनवस्त्रं पट्टुपीताम्बरं समर्पयामि यज्ञोपवीतार्थं पुष्पं समर्पयामि अलङ्करणार्थं पुष्पमाला अलङ्कृत्य पुष्पाणि पूजयामि ओम ओंकारिण्ये नमः अतिबलप्रदाय नमः अनुग्रहप्रदाय नमः विराम्ये नमः अंबिकारूपाय नमः अतिवरप्रदाय नमः अभयहस्ताय नमः अनुग्रहप्रदाय नमः ऐश्वर्यकारुण्ये नमः आदित्यवर्णाय नमः अर्चनप्रियाय नमः अलङ्काररूपिण्ये नमः वैष्णवलप्रदाय नमः अक्षररूपिण्ये नमः आदिशक्ते नमः आरोग्यवरप्रदाय नमः गण्डवरप्रदाय नमः आर्याय नमः इन्दिराय नमः इन्दभवनाय नमः जयाय नमः कल्याणवरप्रदाय नमः कर्मनिवारण्ये नमः सत्ये नमः तपसे नमः चित्रे नमः मनसे नमः यज्ञवाटिका विलासन्ये नमः सर्वमङ्गलाय नमः शाङ्कर्ये नमः शङ्कास्ताय नमः सिद्धिदाय नमः कमलास्ताय नमः योगिन्ये नमः मूलभूताय नमः वरवर्णे नमः मंत्रिणे नमः यंत्रिणे नमः योनिरूपाय नमः निलाय नमः माया नमः नासिकाय नमः रम्याय नमः मूलधारिण्ये नमः सकप्रियाय नमः कालप्रियाय नमः नासिकाय नमः बालाधिकाय नमः देवमात्रे नमः पुण्याय नमः अंबुजाय नमः कीर्तनाय नमः वाण्ये नमः यशस्विने नमः कस्तूरी तिलकाय नमः सकप्रियाय नमः याविन्ये नमः दयामन्ये नमः नागाभरणाय नमः जरत्काराय नमः जगद्गौर्ये नमः मानसाय नमः शुद्धयोगिन्ये नमः नागभगिन्ये नमः सेवाय नमः नागेश्वरे नमः जरत्कारुप्रियाय नमः अस्तिका माताय नमः विषहरण्ये नमः महाज्ञानयोगिन्ये नमः कालसर्पदोष निवारण्ये नमः कश्यपपृत्तिन्ये नमः ब्रह्मसृष्टिकर्ते नमः तपयोगिन्ये नमः महामात्रा दीक्षाय नमः तपस्विने नमः श्वेतवर्णाय नमः रत्नभूषणभूषिताय नमः नागयज्ञोपवेदिने नमः उमाय नमः विश्वकारुण्ये नमः गौमत्ये नमः वासुकी सौदर्ये नमः कैसर्ये नमः सर्वसौभाग्यदायिन्ये नमः वशीकरण्ये नमः भवमोक्षकारुण्ये नमः निर्गुणप्रियाय नमः तंत्ररूपाय नमः वृत्तिधाय नमः ग्रह निवारणकारण्ये नमः संतान अनुग्रहकारण्ये नमः संप्रदाय नमः सर्वदोष निवारण्ये नमः चैत्रे नमः ईश्वरकर्ताय नमः रौद्रे नमः सर्वांगे नमः श्रद्धाय नमः सौख्यवरप्रदाय नमः सुंदरवदनाय नमः सर्वांगे नमः सर्वांतरंगाय नमः श्री मानसादेव्यै नमः नानाविध परिमल पत्र पुष्प अक्षतानि समर्पयामि धूपमाग्रापयामि दीपं दर्शयामि
राजवैश्रवणाय महाराजाय नमः। ओम तद्ब्रह्मा ओम तद्वायुः ओम तदात्मा ओम तत्सत्यम् ओम तत्सर्वम् ओम तत्पुरुर्नमः। तत्सर्वभूतेषु गुहायां विष्णुमूर्तिषु त्वं यज्ञस्तं वषट्कारस्त्वम् इन्द्रस्त्वं रुद्रस्त्वं विष्णुत्वं ब्रह्मत्वं प्रजापतिः त्वं ददापः पूज्योतिरुधो अमृतं ब्रह्म। भूर्भुवस्सुवरं कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। वाग्देवी च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात्। नागरूपे च विद्महे चरत्कारुपत्न्यै च धीमहि तन्नो मानसा प्रचोदयात्। मानसादेव्यै नमः। मन्त्रपुष्पं समर्पयामि। यानि कानि च पापानि जन्मानि कृतानि तानि प्रदक्षिणं प्रदक्षिणं पदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्पदात्रहे मां यादेव। शरणागतवत्सला చెప్పండి అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్య భావేన రక్ష రక్ష మానసాదేవ్యై నమః। మమ పరిపూర్ణ అపరాధ నమస్కారం సమర్పయామి। మీకు కొంచెం లేట్ అయినా పర్వాలేదు కదా? ఉంది స్వామి.